शिवमहिम्नः स्तोत्रम् गजाननं भूतगणादिसेवितं कपित्थजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। श्रीपुष्पदन्त उवाच महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्तोयि गिरः अथावाच्यः सर्वा स्वमतिपरिणाम बधिगृणन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानम् तव च महिमा वाङ्मनसयो रतव्यावृत्यायं चकितमविधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवत स्तव ब्रह्मन् किं वा गपिसुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबोधेर्व्यवसिता तवैश्वर्यं यत्तत् जगदुदय रक्षा प्रलयकृत् त्रयीवस्तुं व्यस्तं त्रिशिषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधत इहैके चडधिया किमिह किङ्काय स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्यैत्या यवनशरदोस्थो हतधियः कुतर्कोऽयं काश्चिन् मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगता मधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरशंसेरत इमे त्रयी सांख्यं योगः पशुमतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः मध्यमिति च रुचीनां वैचित्यात् ऋजुकुटिलनानापथजुषां निर्णामेको गम्यस्त्वमसि पयसामर्णवैव महोख्यः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीया तव वरद तन्त्रोपकरणं सुरास्तां ताम्रेद्धिं दधति तु भवद्भ्रो प्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतेर्विस्मित इव स्तुवञ्जिहृणेमि त्वां न खलु ननु धृष्टा मुखरता तवैश्वर्यं यत्नात् यदुपरिविरञ्चिर्हरिरधः परिच्छेतुं याता बनलमनलस्कन्धवपुषः ततो भक्ति श्रद्धा भरगुरुगृणाभ्यां गिरिशयत् स्वयं तस्ते ताभ्यां तव किमनुवेतेर्न फलति
अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहून् न भृतरणकण्डूपरवशान् शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरवे स्फूर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पाताले प्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदि श्रोत्राम्नो वरद परमोच्चैरपि सति मधश्चक्रे बाणः परिजन विधेयस्त्रिभुवनम् न तच्चित्रं तस्मिन् बरिबसितरि त्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अखाण्डः ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्या स्त्रिनयनविषं संवृतवतः सकल्माषः कण्ठे तव न कुरुते नो श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयनो यस्य विशिखा सपश्यन्निशत्वा मितरसुरसाधारणमभूत् स्मरः स्मर्ताव्यात्मा नहि वशिषुपथ्या परिभवात् महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यात् भुजपरिघरुग्नः ग्रहगणम् मुहूर्द्योर्द्योस्थन्या त्यनिभृतजटातादिततटा जगद्रक्षायै त्वं नटसि ननु मामैव विभूतात् वियद्व्यापीतारा गणगुणितफेनोद्गमरुचि प्रवाहो वाराम्यः वृषतलघुदृष्टः शिरसि ते जगद्द्वीपाकारं जलधिवलयं तेन कृतमि त्यनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथक्षोणीयन्त शतधृतिरगेन्द्रो धनुरथो रथाङ्के चन्द्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधेये क्रीडन्त्यो न खलु परतन्त्रा प्रबुधिया हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेकोने तस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतो सोप्ते जाग्रत् त्वमसि फलयोगे क्रतुमताम् क्व कर्मा प्रद्धस्त्वं फलति पुरुषाराधनमृते अतस्त्वं सम्प्रेक्ष्य क्रतशु फलदानप्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसुजनः क्रियादक्षो दक्ष क्रतुपतिरधीशस्तनुभृता मृषीणां मार्तिज्यं शरणदसदस्यासुरगणा क्रतुभ्रस्तत्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तु श्रद्धा विधुरमभिचाराय हि मखा प्रजानाथं नाथ प्रसभवभिकं स्वं दुहितरं गतं रोहितभूतां रिरमयिषु मृष्यस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेद्यापि त्यजति न मृगव्याधरवसः स्वलावण्याशंसा धृतधनुषमर्राय तृणवेत्
पुरः प्लोष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरत देहार्धघटना दवैति त्वामद्धा बत वरद मुग्धायुवतयः श्मशाने स्वाक्रीडा स्मरहर पिशाचा सहचरा चिता भस्मालेपः स्रगपिर्णिकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यचित्ते सविदमवधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृदयिव निमज्ज्यामृतमये दधन्त्यं तस्त्वं किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वं सोमः त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयी त्रिस्त्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरा नकाराद्यैर्वर्ण स्त्रिभिरभिदधत्तीर्ण विकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमनुभिः समस्तं व्यस्त्वं त्वं शरणद गृह्णात्योमिति पदम् भवः शर्भो रुद्रः पशुपतिरथोग्रः सह महा तथा भीमेशान द्वितीयदभिधानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणहित नमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमो नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलर्जसे विश्वोत्पत्तौ भावाय नमो नमः प्रबलतं से तत्संहारे हाराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्य शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेतं क्वचितव गुणशीलोल्लङ्घनीशस्वदृद्धि इति चकित मम मन्दे कृत्य मां भक्तिराधात् वरद चरणयोस्ते वाक्यपुष्पोपहारम् असितिगिरिसमस्यात् कज्जलं सिन्धुपात्रे सुरतरुवर्शाखा लेखनी पत्रमुर्विं लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौले ग्रथितगुणमहिम्नः निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुवृत्ते स्तोत्रमेतच्चकार अहरहरनवद्यं दुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यास्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमाश्च दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रिया महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीम् आसमाप्तमिदं स्तोत्रं सर्वमीश्वरवर्णनम् अनौपम्यं मनोहारि पुण्यं गन्धर्वभासितं महेशाना परो देवो महिम्नो नापरास्तुतिः अघो नान्ना परो मन्त्रो नास्ति तत्त्वं गुरौ परं कुसुमदसनाम सर्वगन्धर्वराजः शशिधरवरमौलिर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षिद् दिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेता व्रजति शिव समीपं किन्नरस्तूयमानं स्तवनमिदमघोघं पुष्पदन्तप्रणीतं श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किलबिषहरेण हरप्रियेण
कंठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इत्येषा वाङ्मयी पूजा श्रीमत्शङ्करपादयो अर्पिता तेन देवेश प्रीयतां मे सदा शिवः यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वरः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।